टोटकों से परेशान हैं तो माता चामुंडा के इस दिव्य मंत्र को श्रवण करिए। सभी दिशाओं से आपकी सुरक्षा होगी। इस मंत्र को पढ़ते हुए यदि कील अभिमंत्रित कर जिस जगह लगा देते हैं वहां कोई भी दुष्ट आत्मा प्रवेश नहीं कर पाती है। इस मंत्र को श्रवण करने से अति लाभ होता है, इसलिए इस मंत्र को हमेशा श्रवण करना चाहिए। तो लीजिए, सुनते रहिए। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापरेभ्यः अष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चंडी ह्रीं ह्रौं ठः ठः ओम श्री चंडिकाय नमः। ओम ह्रीं चामुंडा भ्रकुटी अटठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्वेभ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः
रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः
रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः
अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रवटिः अठठा से भीमदर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अठठा से भीमदर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अठठा से भीमदर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रवटिः अठठा से भीमदर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अठठा से भीमदर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अठठा से भीमदर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटिः अठठा से भीमदर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अठठा से भीमदर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अठठा से भीमदर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटिः अठठा से भीमदर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्रीचण्डिकाय नमः। ॐ ह्रीं चामुण्डा भ्रकुटी अठठा से भीमदर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः
अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवापदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः। ॐ ह्रीं चामुण्डा भृगुटिः अठठा से भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः
रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः चौरेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः दुष्टजनेभ्यः सर्वेभ्यः सर्वोपद्रवेभ्यः चण्डी ह्रीं ह्रौं ठः ठः ॐ श्री चण्डिकाय नमः ॐ ह्रीं चामुण्डा भ्रकुटी अट्टहासे भीम दर्शने रक्षः रक्षः रेभ्यः वजुर्भ्यः अग्निभ्यः शवपदेभ्यः